जब कर्ज का बोझ बढ़ जाए और किस्मत के दरवाजे बंद दिखे, तो उसे पुकार जो कुबेर का भी रक्षक है। दरिद्र दुख दहनम सुवर्ण वृष्टिकारणम अष्टसिद्धिदायकं नवनिधिप्रदायक्षकम् रणरोग विनाशकं व्यापार वृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेर मित्र मारुतिं महालक्ष्मी कृपायुतम् सर्वबाधा निवारकं तनमामि संकटहारकम्। दरिद्र दुःख दहनं सुवर्ण वृष्टिकारकम् अष्टसिद्धिदायकं नवनिधि प्रदारक्षकम् ऋणरोग विनाशकं व्यापार वृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेर मित्र मारुतिं महालक्ष्मी कृपायुतम् सर्वबाधा निवारकं तनमामि संकटहारकम्। दरिद्र दुःख दहनं सुवर्ण वृष्टिकारणम् अष्टसिद्धिदायकं नवनिधि प्रदारक्षकम् कुबेर मित्र मारुतिं महालक्ष्मी कृपायुतम् सर्वबाधा निवारकं तनमामि संकटहारकम् दरिद्र दुःख दहनं सुवर्ण वृष्टिकारणम् अष्टसिद्धिदायकं नवनिधि प्रदायकम् ऋणरोग विनाशकं व्यापार वृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेर मित्र मारुतिं महालक्ष्मी कृपायुतम् सर्वबाधा निवारकं तनमामि संकटहारकम्। दरिद्र दुःख दहनं सुवर्ण वृष्टिकारणम् अष्टसिद्धिदायकं नवनिधि प्रदायकम् ऋणरोग विनाशकं व्यापार वृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेर मित्र मारुतिं महालक्ष्मी कृपायुतम् सर्वबाधा निवारकं तनमामि संकटहारकम् दरिद्र दुःख दहनं सुवर्ण वृष्टिकारणम् अष्टसिद्धिदायकं नवनिधि प्रदायकम् ऋणरोग विनाशकं व्यापार वृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेर मित्र मारुतिं महालक्ष्मी कृपायुतम् सर्वबाधा निवारकं तनमामि संकटहारकम्।
दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम्
ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम्
ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम्
दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम्
ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुक्तम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम्। दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम्
कृपायुतं सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुक्तम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम्
सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदारक्षकम् कुबेरमित्रमारुतिं महालक्ष्मी कृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मी कृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मी कृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मी कृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मी कृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मी कृपायुतम्
सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदारक्षकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदारक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम्
सिद्धिदायकं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायक्षकम् रणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायक्षकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्व
दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायक्षकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायक्षकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम्
वृद्धिकारकम् स्वर्णमुद्रापूरितम् भण्डारगृहरक्षकम् कुबेरमित्रमारुतम् महालक्ष्मीकृपायुतम् सर्वबाधानिवारकम् तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनम् सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकम् नवनिधिप्रदायक्षकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनम् सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकम् नवनिधिप्रदायक्षकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनम् सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकम् नवनिधिप्रदायक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं
सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतं सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतं सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारकम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतं सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतं सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतं सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतं सर्वबाधानिवारकं तनमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् ऋणरोगविनाशकं
विनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतिं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनिधिप्रदायकम् नरेणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम् कुबेरमित्रमारुतं महालक्ष्मीकृपायुतम् सर्वबाधानिवारकं प्रणमामि सङ्कटहारकम् दरिद्रदुःखदहनं सुवर्णवृष्टिकारणम् अष्टसिद्धिदायकं नवनेत्रिदायकम् नुरिणरोगविनाशकं व्यापारवृद्धिकारकम् स्वर्णमुद्रापूरितं भण्डारगृहरक्षकम्